सर्वेभ्यो नमः। एतत्तु विदितचरमेव यत् अस्मिन् जगति सर्वेपि मनुष्याः आनन्दम् इच्छन्ति। आनन्दस्य प्राप्त्यर्थं वस्तुद्वयम् आवश्यकमस्ति। प्रथमम् आरोग्यं, द्वितीयं च ज्ञानम्। इदम् उभयमपि अस्माकं वैदिकवाङ्मये समाविष्टमस्ति। कथं पश्यामः। अस्माकम् आयुर्वेदे रोगस्य प्रतिकाराय किं किं कर्तव्यम्, अस्माकम् आहारः कीदृशः स्यात् इति सर्वमपि उक्तमस्ति। परन्तु तस्य आयुर्वेदस्य भाषा संस्कृतमस्ति। अतः यदि अस्माभिः आरोग्यमिष्यते तर्हि आयुर्वेदः तु अवश्यम् अध्येतव्यः, किञ्च तदर्थं संस्कृतमपि अध्येतव्यम्। एकं संशोधनमपि कृतमस्ति यत् संस्कृतस्य उच्चारणेन अस्माकं ज्ञानतन्तवः बुद्धिश्च विकसन्ति। अद्यतनाः जनाः शिक्षां प्राप्य उपाधिं तु लभन्ते, परन्तु वैयक्तिकं, कौटुम्बिकं, सामाजिकं, धार्मिकं, आध्यात्मिकं च जीवनं कथं जीवनीयं तद् न जानन्ति। अतः एव दुःखं लभन्ते। एतेषां सर्वेषामपि विषयाणां मार्गदर्शनम् अस्माकं वैदिकवाङ्मये अर्थात् वेदादिशास्त्रेषु उक्तमस्ति। अन्यच्च तानि शास्त्राणि संस्कृते वर्तन्ते। अतः यदि वैदिकवाङ्मयस्य अभ्यासः कर्तव्यः तर्हि संस्कृतं तु अवश्यमेव अध्येतव्यम्। वयं सर्वे जानीमहे यत् विश्वस्य प्राचीनतमं पुस्तकमस्ति ऋग्वेदः। ऋग्वेदस्य च भाषा अस्ति संस्कृतं। तेन ज्ञायते यत् संस्कृतं प्राचीनतमा भाषा अस्ति। संस्कृतभाषायां 2,1,78,50,50,000,000 शब्दाः सन्ति। एतावदेव न, अपितु व्याकरणस्य साहाय्येन अन्येऽपि नवीनाः शब्दाः निर्मातुं शक्यन्ते। अन्यभाषासु एकस्य अर्थस्य कृते कदाचित् एकः शब्दः भवति अथवा द्वित्रयः शब्दाः भवन्ति, परन्तु संस्कृतभाषायाम् एकस्य अर्थस्य कृते अनेकाः शब्दाः भवन्ति। यथा जलस्य कृते शताधिकाः शब्दाः सन्ति। फोर्ब्स मैगजीन् मध्येऽपि प्रकाशितमस्ति यत् संगणकस्य कृते उत्तमभाषा अस्ति संस्कृतम्। पुराकाले कुन्तामाता अपि संस्कृतस्य मन्त्रोच्चारणेन एव पञ्चपाण्डवान् लेभे। एतावती शक्तिः अस्ति अस्माकं संस्कृतभाषायाम्। अतः अस्माभिरपि संस्कृतम् अध्येतव्यम्। संस्कृतं च अधीत्य शक्तिः, आरोग्यं, सुखं च लब्धव्यम्। अन्ते पङ्क्तिद्वयम् उक्त्वा मम वाचं विरमयामि। संस्कृतस्य सेवनं मातृभूमिवन्दनं श्रद्धया विधीयतां निष्ठया विधीयताम्। भारतीय संस्कृतेश्चिन्तनं सनातनं श्रद्धया विधीयतां निष्ठया विधीयताम्। श्रद्धया विधीयतां निष्ठया विधीयताम्। इति ओम शम्।